नमस्ते भगिनी। नमस्ते भगिनि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ सप्तविंशतितमं दशकं क्षीराब्धिमथने कूर्मावतारवर्णनम्। दुर्वासासुरवनिता ताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं काक्षान्तिस्त्वदितरदेव तां शजानां शापेन प्रथितत शापेन प्रथितजरेथ निर्जरेन्द्रे देवेश्य देवेष्यप्यसुरजितेषु निष्प्रभेषु सर्वाध्याः कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्मादैस्तुत महिमा चिरन्तदानीम् प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिं पीयूषं परिमथित तेन पर्यचास्त्वम् सन्धानं कृतवति दानवैसुरौघे मन्थानं नयति मदेन मन्दराद्रिम् भ्रष्टेऽस्मिन् रिपीट् भगिनि। सन्धानं कृतवति दानवैः मन्थानं नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदर भ्रष्टेऽस्मिन् बदर विमोद्वहन् खगेन्द्रे सद्यस्त्वौ विनिहितवान् पयः पयौधौ आधायद् द्रुतमथ वासुकिवरत्रां पाथौधौ विनिहित सर्वबीजजाले प्रारब्धे मथनविधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोऽसुरारीं शुब्धाद्रौ शुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतर भारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषिः कमठतनुं कठोरपृष्ठां वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्भोधिः कुहतर अम्भोधिः कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथ मुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेर्थुर्दृढमिह सम्मदेन सर्वे आविश्यद्वितय गणेऽपि सर्पराजे वैवश्यं वैवश्यं परिशमयन्न वृधस्तान् उद्दामभ्रमणजवोन्नमद्गिरीन्द्रन् यस्तैकस्थिरतर हस्तपङ्कजन्त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदात् उद्भ्रान्ता नुनुवुरुपात्त पुष्पवर्षाः
दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि दार्ते कारुण्यात्तव किल देववारिवाहाः प्रावर्षन् नमरगणान् दैत्यसङ्घान् उद्भ्राम्यद्बहुतिमिनक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वङ्करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। Uttamam Bhagini Uttamam. Couple of places and I will ask you to repeat. Second, 2.2. 2.2. Pradushya 2.2 Bhagini, sorry. Oh, sorry. 2.2. देवेष्यप्सुरजिति देवेष्यप्य देवेष्वप्यसुरजितेषु निष्प्रभेषु. Very good. Not yakara, it is vakara. Third pada, 3.4. 3.4. पीयूषं परिमथतेति पर्यशास्त्वं. Very good. Something we did last time. By parimati, mate, something. On the fifth, okay. I think the first, why did I put it? Yeah, first part of the first 5.1. आधायद्रुतमथ वासुकिवरत्राम्. Okay. 9, 1 and 2. Yes. 9, 1 and 2. उद्दामभ्रमणजवोन्नमद्गिरीन्द्रन् यस्तैकस्थिरतरहस्तपङ्कजन्त्वाम्. Yeah, I didn't follow that. I didn't find any mistake in the first Bhagini, but I didn't follow it. Yeah. Dhanyavadak Bhagini. धन्यवादः भगिनी. Namaste Bhagini. Yes. अथ सप्तविंशतितमं दशकं क्षीराब्धिमथने कूर्मावतारवर्णनम् दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रम् काक्षान्तिस्त्वदितरदेवतांशजानाम् शापेन प्रतिथजरेथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु सर्वाद्याः कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यैस्तुतमहिमा चिरन्तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वम्. सन्धानं कृतवति दानवैसुरौघे मन्थानन्नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वौ विनिहितवान् पयः पयोधौ आधाय द्रुतमथ वासुकिवरत्रां पाथोधौ विनिहित सर्वबीजजाले प्रारब्धे मथन विधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोः सुरारीन्
क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषी कमठतनुं कठोरपृष्ठाम् वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्भोधेः कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथमुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेतुदृढमिह सम्मदेन सर्वे आविश्यद्वितयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उद्दामभ्रमणजवोन्न मद्गिरीन्द्रन्यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयाः प्रमोदात् उद्भ्रान्तानुनुवुरुपात्तपुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात्तव किल देववारिवाहाः प्रावर्षन्नमरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्बहुतिमिनक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वङ्करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते उत्तमं भगिनी. A couple of places. 7.4 भगिनी. 7.4 4. निर्मग्नं क्षितिधरनाथ मग्नंग इंग भगिनी अनुस्वरा रोल. निर्मग्नं क्षितिधरनाथ. निर्मग्नं क्षितिधरनाथमुन्निनेथ. Very good. 9.3. 9.3 अभ्रान्ते विधिगिरिशादयः प्रमोदात् Shadaya. Shadaya. Something like that. Two dirgha it came in, but now Yes. it's good. धन्यवाद. धन्यवाद. नमस्ते भगिनी. नमस्ते भगिनी. अथ सप्तविंशतितमं दशकं क्षीराब्धिमथने कूर्मावतारवर्णनं दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृतिते शशापशक्रं काक्षान्तिस्त्वदितरदेवदां सजानां शापेन प्रथितजरेथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवाः निर्वाणप्रभव समं भवन्तमापुः ब्रह्मात्यै स्तुतमहिमा चिरन्तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवातिदिजकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वं सन्धानं कृतवति दानवैः मन्थानन्नयति मदेन मन्दरात्रिं भ्रष्टेऽस्मिन्
पदरमिवोद्वहन् खगेन्द्रे सत्यस्त्वौ विनिहितवान् पयः पयोधौ आधाय धृतमत वासुकिवरत्रां पार्थोधौ विनिहित सर्वबीजजाले प्रारब्धे मथन विधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोऽसुरारे शुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतर भारतो निमग्ने देवेषु व्यतिततमेषु तत्प्रियैषीः प्राणैः श्रीकमठतनुं कठोरभृष्ठां वज्रातिस्थिरतरकर्परेण विष्णु विस्तारात् परिगतलक्षयोजनेन अम्भोधेः कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथ मुनिनेथ उन्मग्ने जठिति तदा धराधरेन्द्रे निर्मेथुर्दृढमिह सम्मदेन सर्वे आविश्य त्वितयः कणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उद्धाम भ्रमण गिरीन्द्रन्यस्तकैस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादय प्रमोदात् उद्भ्रान्तानुनुवुरुपातपुष्वर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदात्ते कारुण्यात्तव किल देववारिवाहाः प्रावर्षन्नमरगणान् दैत्यसङ्घान् उद्भ्राम्यत् बहुतिमिनक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे येगस्त्वङ्करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते उत्तमं भगिनी, उत्तमं भगिनी. 1.4 भगिनी. काक्षान्तिस्त्वदितर देवतां षजानां. Very good. Fourth pada, I got a phone call, so I couldn't able to hear it completely. Can you repeat the whole 4 Bhagini? I didn't hear it because. Sandhanam kritavati Santhanam kritavati danavai surauge mantanan nayati madena mandaratrim Brashtesmin padaramivotvaham kakendre satyastvau vinihitavan payodhau. Very good. I didn't hear it because of disturbance in the phone. 6.3. Deveshu yati tatameshu tatpriyaishi pranai. No visarga, Bhagini. We don't need to. At least that's what I remember. There was no visarga. But I wrote like that. Okay. Visarga. Just to check on it, but at least I did. Okay. Okay. 9, 1 and 2 pada. Goes little slower. Dirga, you can take a little bit extra breath. Uddama brahmana Javonamat girindran nyastakaistiratara hasta pangajantvam abrante vidhi girishadaya pramodat. Okay. 1 and 2, you did it third also. Very good. Dhanyavada Bhagini.
धन्यवादः। Namaste Bhagini. नमस्ते भगिनी। Yes, Bhagini. या अथ सप्तविंशतितमं दशकं क्षीराब्धिमथने कूर्मावतारवर्णनं Kurmavatara. Ma dirgha Bhagini. कूर्मावतारवर्णनं दुर्वासासुरवनिताप्तदिव्यमाल्यं क्षत्राय स्वयमुपताय तत्र भूयः नागेन्द्रप्रतिमृदिते चशाभचक्रम् काशान्तिस्द्विदर देवतां शजानां चापेन प्रथितजरेद निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वत्या कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः। Third line, repeat one more time. सर्वात्या कमलजमेत्य सर्वमे देवाः। Okay, okay. You start with the third. ब्रह्मात्यैस्तुतमहिमा चिरन्तधानीं प्रादुष्यन् भरतपुरःपरेण धाम्ना हे देवा दिजिजकुलैर्विताय सन्धिं पीयूषं परिमथतेदि पर्यचास्त्वम् शन्तानं कृतवती तानवै सुरौघे मन्दानं नयति मदेन मन्दराद्रिं प्रस्तेऽस्मिन् पदरमिवेत्वहन् गगेन्द्रे सत्यस्थो विनिहितवान् पयपयोधौ आदाय धृतमथ वासुकि वरद्रां पादोधौ विनिहित सर्वबीजजाले प्रारब्धे मदनवितौ सुरासुरैस्तैः व्याजात्वं पुचकमुखे करोस्सुरारीन् शुद्धात्रौ शुपितजले धरे धतानि दुक्ताप्तौ गुरुधरपारतो निमग्ने ते वेषौ व्यथितमेष तत्प्रियैषी प्राणैषि कम्मडधनु कठोरपृष्ठाम् वज्रादिस्थिरधर कर्परेण विष्णो विस्तारात् परिगतलक्ष योजनेन अम्बोधिङ्कुहरकतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधर नादमुन्निनेथ उन्मत्ने झटिति तदा धराधरेन्द्रे निर्मेतुर्दृढमिक सम्मतेन सर्वे आविशयद्विविधय कनोऽपि सर्पराजे वैवश्यं परिशमयन् अविवृतस्तान् उद्दाम भ्रमण जवोन्नमद्ग्रीन्द्रन्यस्तैकस्थितिधर हस्तपङ्कजन्त्वाम् अप्रान्ते विधिगिरिसदाय प्रमोदात् उत्प्रान्तानुनुरुपात पुष्पवर्षाः दैत्यौके भुजकमुखानिलेन तप्ते तेन वैत्रितशकुलोऽपि किञ्चिदार्ते कारुण्या तव किल देववारिवाहाः प्रावर्षणमरगणान् दैत्यशङ्खान् उद्भ्राम्यत् बहुदिमि नक्रशक्रवाले दद्राप्तौ शिरमति तेऽपि निर्विकारे एकत्वं करयुगकृष्ट सर्पराजः सम्राजन् पवनपुरेश पाहि रोहात् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते. Very good, Bhagini, very good. You improved a lot compared to the first time. Now you have to work on the sha, ja, sa. First pada, first sloka, it was lot of sha came in. In the flow, it was not correct, so I'm not going to go over it. Eighth pada, we work on only one letter today. Eighth pada, eighth, 3 and 4. Can you read one more time? Eighth pada, okay. Eighth one, no? Yeah. Eighth, 3 and 4.
Abhishayat Dvidaya. Shaya kriya. Avishya. Ish, half ish, ya. Avishya. Abhishyat. Avishyat. Abhishyat Dvidaya Kanobi Sarparaje. Go ahead, next one. Vaivashyam Parishamayan Avibrutastan. Okay. Okay. That's okay. But a lot of you are not making much with the ta da mistakes. Ish, you have to work on it. Ish, cha, yeah, work on it. Yeah, your mistakes you are reading lot improved. Let me one. I find little bit, but it's better. Okay. Dhanyawad. Dhanyawad.